అందరికీ నమస్కారం. నా పేరు అనీష్. మా మమ్మీ పేరు శ్వేత. మా డాడీ పేరు రాజు. నేను నేను 5వ తరగతి చదువుతున్నాను. ఇప్పుడు నేను ఫస్ట్ చాప్టర్ చెప్పబోతున్నాను. ఓం శ్రీ కృష్ణాయ పరమాత్మనే నమః. శ్రీమద్భగవద్గీత అథ ప్రథమోऽధ్యాయः. अर्जुन विषाद योगः. धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सवः मामका पाण्डवाश्चैव किमकुर्वत सञ्जय. सञ्जय उवाच दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनस्तदा आचार्यमुपसङ्गम्य राजा वचनमब्रवीत् पश्यैतां पाण्डुपुत्राणाम् आचार्यः महतीं च मूं व्यूढां नृपतपुत्रेण तव शिष्येन धीमता अत्र शूरा महेश्वासाः भीमार्जुनसमायुधि युयुधानो विराटश्च कृपदश्च महारथः पृष्ठकेतुश्चेकितानः काशीराजश्च वीर्यवान् पुरुजित् कुन्तिभोजश्च शैब्यश्च नरपुङ्गवः युधामन्युश्च विक्रान्तः उत्तमौजाश्च वीर्यवान् सौभद्रो द्रौपदेयश्च सर्व एव महारथाः अस्माकं तु विशिष्टाये तानि बोधद्विजोत्तम नायका मम सैन्यस्य संज्ञार्थं तां ब्रवीमि ते भवान् भीष्मस्य कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सौमदत्तिस्तथैव च अन्ये च बहवः शूराः मदर्थे त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः अपर्याप्तं तदस्माकं बलं भीमाभिरक्षितं पर्याप्तं त्विदमेतेषां बलं भीमाभिरक्षितम् अयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि. నెక్స్ట్ భవంతః సర్వ ఏవ హి. మళ్ళీ కంటిన్యూ చేయి. तस्य తస్య सञ्जनयन् हर्षं कुरुरुद्धः पितामहः सिंहनादं विनद्योच्चैः शङ्खं दद्मो प्रतापवान् ततः शङ्खाश्च भैर्यश्च पनवानकगोमुखाः सहस्यैवाभ्यहन्यन्त अशब्दस्तु मूलो भवतु ततः श्वेतैर्हरैर्युक्ते महती स्यन्दने स्थितौ माधवः पाण्डवश्चैव दिव्यौ शङ्खौ प्रदत्मतुः पाञ्चजन्यं हृषीकेशः देवदत्तं धनञ्जयः पौण्ड्रं दद्मो महाशङ्खं भीमकुर्मरुकोदरः अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलः सहदेवश्च सुघोषमणिपुष्पकौ काश्यश्च परमेश्वासः शिखण्डी च महारथः पृष्ठदिन्मो विराटश्च सात्विकिश्च पराजितः సాత్యకిష్టా పరాజితః नृपदो द्रौपदेयाश्च सर्वस्य पृथिवीपते सौभद्रश्च महाबाहुः शङ्खान् दद्मुः पृथक् पृथक् सघोषो धातराष्ट्राणां हृदयानि व्यधारयतु नभश्च पृथिवीं चैव तुमुलो व्यनुनादयन् अधा व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसम्पाते धनुरुद्यम्य पाण्डवः
ऋषिकेशं तदा वाक्यम् इदमाह महीपते अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापयमेच्युत यावदेतान्निरीक्ष्येऽहं योद्धकामानवस्थितान् कैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे योत्समानानवेक्षेऽहं य एतेऽत्र समागताः धार्तराष्ट्रस्य दुर्बुद्धेः युद्धे प्रियचिकीर्षवः सञ्जय उवाच एवमुक्तो ऋषिकेशः गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम् भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षिताम् उवाच पाद पश्येतान् समवेतान् कुरूनिति तत्र पश्य स्थितान् पादः पितॄनादपितामहान् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखींस्तदा स्वशुरान् सुहृदश्चैव सेनयोरुभयोरपि तान् समीक्ष्य स कौन्तेयः सर्वान् बन्धूनवस्थितान् कृपया परयाविष्टः विषीदन्निदमब्रवीत् अर्जुन उवाच दृष्टिमेवं स्वजनं कृष्ण युयुत्सुं समुपस्थितं सीदन्ति मम गात्राणि मुखं च परिशुष्यति वेपदुश्च शरीरे मे रोमहर्षश्च जायते गान्धीवं संसृते हस्तात् त्वक्चैव परिदह्यते न च शक्नोमि वस्तातुं प्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयोनुपपश्यामि हत्वा स्वजनमाहवे न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च खिन्नो राजेन गोविन्द किं भोगैर्जीवितेन वा येषामर्धे काङ्क्षितं नः राज्यं भोगा सुखानि च त इमेव स्थिता युद्धे प्राणान् त्यक्त्वा धनानि च आचार्यः पितरः पुत्राः तदेव च पितामहाः मातुला श्वशुराः पौत्राः शालासम्बन्धिनस्तदा एतान् न हन्तुमिच्छामि घ्नतोऽपि मधुसूदन अपि त्रैलोक्यराज्यस्य हेतोः किन्नु मही कृते निहत्य धार्तराष्ट्राणः कापीति स्या जनार्दन पापमेवाश्रयेदस्मान् हत्वेतानाततायिनः तस्मान्नर्हा वयं हन्तुं धार्तराष्ट्रान् स्वबान्धवान् स्वजनं हि कथं हत्वा सुखिनः स्याम सुखिनः स्याम माधव सुखिनः स्याम माधव यद्यप्येतेन पश्यन्ति लोभोपहत चेतसः कुलक्षयकृतं दोषं प्रपश्यद्भिर्जनार्दन కాదు కాదు మళ్ళీ చెప్పు యద్యపేతేన పశ్యంతి यद्यप्येतेन पश्यन्ति लोभोपहत चेतसः कुलक्षयकृतं मित्रद्रोहे च पातकम् कथं न ज्ञेयमस्माभिः पापादस्मान्निवर्तितुं कुलक्षयकृतं दोषं मित्रद्रोहे च पातकम् कथं न మళ్ళీ కుల క్షయకృతం దోషం ప్రపశ్యద్భిర్జనార్దన कुलक्षयकृतं दोषं प्रपश्यद्भिर्जनार्दन ఉమ్. कुलक्षयन्ति कुलधर्मा सनातनाः धर्मे नस्ते कुलं कृत्स्नम् अधर्मोऽभिभवत्युत अधर्माभिभवात् कृष्ण प्रद्युषन्ति कुलस्त्रियः स्त्रीषु दुष्टार्षु वार्ष्णेय जायते वर्णसङ्करः सङ्करो नरकायेव कुलज्ञानां कुलस्य च पतन्ति पितरो ह्येषां लुप्तपिण्डोदक क्रियाः
दोषैरेतैकुलज्ञाना वर्णसङ्करकारकैः उत्साद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः उत्सन्नकुलधर्माणां मनुष्याणां जनार्दन नरके नियतं वासः भवतीत्यनुशुश्रुमा अहो बत महत्पापं कर्तुं व्यवस्थिता वयं यद्राज्यसुखलोभेन हन्तुं स्वजनमुद्यताः यदि माम प्रतीकारम् अशास्त्रं शास्त्रपाणयः दातराष्ट्र रणे हन्युः तन्मे क्षेमतरं भवेत् सञ्जय उवाच एवमुक्त्वार्जुनः साङ्ख्ये रथोपस्थोपाविशत् विसृज्य शरं चापं शोकसंविघ्नमानसः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगो नाम प्रथमोऽध्यायः। జయ గురుదత్త అనీష్. ఆ జై గురు. మహాప్రాణాలన్నీ ఈక్వల్ గా చెప్పాలి. కొన్నేమో గట్టిగా స్ట్రెస్ చేయకూడదు, కొన్నేమో లైట్ గా చెప్తున్నాం. అలా కాదు, అన్ని ఈక్వల్ గా చెప్పాలి మహాప్రాణాలు. ఓకేనా? ఇది చూడన్న 46 లో ఏది మామ ప్రతీకారం అశస్త్రం శస్త్రపాణయ, అక్కడేదో చిన్న సౌండ్ తేడా వచ్చింది. శస్త్రపాణయ. అట్లాగే 38 39 ఆ మిత్రద్రోహేచ పాతకం ప్రపశ్యద్భి జనార్దన్, అది కన్ఫ్యూజ్ అయ్యావు. ఇంకోటి 34 లో చూడన్నా, ఆచార్య పితర పుత్రాః తథైవ చ పితామహాః. పితామహః కాదు, పితామహాః. ఓకేనా? ఓకే మ్యామ్. జై గురు. జై గురుదత్త మ్యామ్.